जनाय कथितं नियमावसाने मारोत्सवं त्वमत साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापुरयो मुरळिकां यमुनावनान्ते सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तराळं त्वद्वेणुनादमुपकर्ण्य विभोत्तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहक्ष्यः सर्वं विसृज्य मुरळीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य कृदार्धपूषाः त्वामागता ननु तथैव विभूषिताप्यः ता एव संरुचिरे तव लोचनाय हारं निदम्बभुवि काचन धारयन्ती काञ्चीं च कण्डभुवि देवसमागता त्वां हारित्वमात्मजगनस्य मुकुन्दतुभ्यं व्यक्तं बभाषैव मुग्धमुखी विशेषात् काचित्कुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयादिभारराज्याभिषेक विधये कलशीधरेव काचिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्यः देहं विधूय परचित्सुखरूपमेकं त्वामाविशन् परमिमाननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गतः परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन् अमृतमश्रममश्नुवीय अप्यागदाभिरभितो व्रजसुन्दरीभिः मुग्धस्मिदात्र वदनः करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृत्य हर मे पवनेशरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।